यन्त्रयोतः पुनस्ते वैशान् चित्तम् प्रमुधा विनेशोधाकाधाकृणाम् भुवनस्य यस्मदिर्देवयो सभितारमभिनाशिनाहम्यज्ञमश्विना फलः पुरक्षो प्रजायै हर्यस्वस्य कर्म हरिमो भेदिनन्द्वा पुष्पाद्यास्य पुष्पिणीः हस्तमलम् पुत्रबोत्रम् वन्दे पार्वती परमेश्वरौ उमामहेश्वराभ्यः नमः श्रीलक्ष्मीनारायणदेवताभ्यो नमः प्रार्थनानमस्कारान् समर्पयामि सरस्वी निर्मिदर्पणि ओम् केशवाय स्वाहा ओम् नारायणाय स्वाहा ओम् माधवाय स्वाहा गोविन्दा नमः लक्ष्मे नमः रुद्र नमः त्रिक्वर नमः बाबला नमः श्रीधर नमः श्रीगिर नमः पुनाभार नमः नमोदर नमः आविष्याभिवृद्ध्यर्थम् मार्कण्डेयाभिवृद्ध्यर्थम् कुमार्याः हरितथगोत्रवति मेधाशाङ्करी नामधेयवति हरिततगोत्रवत्याः मेधाशाङ्करी नामधेयवत्याः आविष्याभिवृद्ध्यर्थम् मार्कण्डेयाभिवृद्ध्यर्थौ हरिततगोत्रवती अवस्थासु मनः वाक् वाक् इन्द्रिय रहसि रहसि व्यापारैः व्यापारैः प्रकाशे च प्रकाशे च ज्ञानतः ज्ञानतः अज्ञानतश्च अज्ञानतश्च मया कृतानां कृतानां पापानां पापानां निवृत्तिद्वारा निवृत्तिद्वारा आयुष्य आयुष्य अभि अभि वृद्ध्यर्थं वृद्ध्यर्थं महापातक महापातक दिष्टरूप दिष्टरूप निवृत्त्यर्थं ज्ञानतः अज्ञानतश्च
इत्यर्थम् मम सङ्कल्पिता सर्वकार्या दिग्विजया सिद्ध्यर्थम् सकला अभीष्टा प्रदायका श्रीबाला त्रिपुरसुन्दरी समेता महालिङ्गा परमशिवा देवता अनुग्रहा प्रसादेन च परचक्रा परतन्त्रा परयन्त्रा परमन्त्रा परकृत्य मारणादि దోష ఉపద్రవాది వర్తిష్యమాన సూచిత ఆగామి వాత పిత్త తపోద్భవ నానా కారణ నిమిత్త జ్వర శివరహస్య ప్రోక్త కైలాసయంత్ర హస్తారేణ మూలమంత్ర సంపుటిత సద్యోజాత మహన్యాస పూర్వక ఏకాదశ రుద్ర అభిషేచన పూర్వక బిల్వపత్ర సహిత పుష్పార్చన ఆఖ్యం కర్మ కరిష్యమాణ మదంగత్వేన ఆయుర్దేహి పుత్రి మే గణనాయ
Thank you.
Yeah.
Yeah.
ప్రియాలయ్యారు
Yeah.
మంత్రం అథర్వేద ప్రియ అథర్వేద అవధారయ Come on.